ओङ्कारपञ्जरसुखीम् उपनिषदुद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्याम् अन्तर्विभावये गौरीम् दयमानदीर्घनयनां देशिकरूपेण दर्शिताभ्युदयां वामकुचनिहितवीणां वरदां सङ्गीतमातृकां वन्दे वरदां सङ्गीतमातृकां वन्दे श्यामतनुसौकुमार्यां सौन्दर्यानन्द सम्पदोन्मेषां तरुणिमकरुणापूरां मदजलकल्लोललोचनां वन्दे नखमुखमुखरितवीणानादरसास्वाद नवनोल्लासं मुखमम्बमोदयतु मां मुक्ताताटङ्क मुग्धहसितं ते सरिगमपधनिरतां तां वीणासङ्क्रान्तकान्तहस्तां तां शान्तां मृदुलस्वान्तां कुचभरतां तां नमामि शिवकान्ताम् अवटुतटघटितचूलिताडित तालीपलाश ताटङ्कां वीणावादनवेला कम्पितशिरसां नमामि मातङ्गीं नमामि मातङ्गीं वीणारवानुषङ्गं विकचमुखाम्भोज माधुरीभृङ्गं करुणापूरतरङ्गं कलये मातङ्गकन्यकापाङ्गं मणिभङ्गमेचकाङ्गीं मातङ्गीं नौमि सिद्धमातङ्गीं यौवनवन सारङ्गीं सङ्गीत अम्भोरुह अनुभवभृङ्गीं मेचकमासेचनकं मिथ्यादृष्टान्तमध्यभागं ते मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं मन्ये मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं मन्ये नवरत्नमयमेतद्रचितं मातङ्गकन्यकाभरणं यः पठति भक्तियुक्तः स भवेद् वागीश्वरः साक्षात् इति कालिदासकृत श्रीश्यामला नवरत्नमालिका स्तोत्रं सम्पूर्णम्।